Welcome to EPG पाठशाला. EPG पाठशाला कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतम्. अद्य लघुशब्देन्दु शेखरग्रन्थस्य परिभाषा प्रकरणम् आधृत्य सूत्रस्य विचारः करिष्यते. सूत्रं भवति तस्मिन् नीति निर्दिष्टे पूर्वस्य इति. आलोच्य विषयस्य मुख्यांशाः वर्तन्ते. तस्मिन् नीति सूत्र व्याख्यानम् इति तस्मिन्नीति पदयोः अर्थविचारः, परिभाषायाः लिङ्गं, सत्सप्तम्याम् अस्याः अप्रवृत्तिः, परिभाषायाः अप्रवृत्तिस्थलानि, अंशत्रयं, परिभाषात्वव्यवहारः. इदं परिभाषासूत्रं भवति. लिङ्गवत्वे सति नियामकत्वं परिभाषात्वम्, अनियमे नियमकारिणीत्वं नियामकत्वं. परिभाषाशास्त्रं किमपि विधिसूत्रं समुचित शब्द सन्निवेश संकोचादिना प्रवर्तयति. तेन शिष्ट प्रयुक्तः शब्दः सिद्ध्यति इति. अतिप्रसक्तं च निवर्तयति. अतः विधिसूत्रादि प्रवृत्ति निवृत्तिरेव परिभाषाशास्त्र व्यापारः. यह सनिंदा उपालभ्यः तत्र स्यात् परिभाषणम् इति कोशवचनं वर्तते. परिभाषा परिभाषणयोः शब्दयोः न कश्चन अर्थभेदो वर्तते, केवलं प्रत्ययभेदः वर्तते. परिभाषणम् इत्यत्र ल्युट् प्रत्ययः, परिभाषा इत्यत्र घञ् प्रत्ययः. उभौ प्रत्ययौ समानार्थकौ. अत्र अनियमत्वं विधिशास्त्रस्य निन्दा. यथा इको जणचि इति विधिसूत्रं वर्तते. अचि परे इको जणं विदधाति संहितायां विषये इति सूत्रार्थः. उदाहरणं यथा शुद्धि युक्त उपास्यः. अत्र धी घटक इकारस्य उपास्य घटक उकार परत्वात् अच् परत्वम् अस्ति. सुघटक उकारस्यापि धी घटक इकार परत्वात् अच् परत्वं वर्तते. उपास्य घटकस्य उकारस्य पा घटक अकार परत्वात् अच् परत्वं वर्तते. अतः एतेषु त्रिषु कस्य इकः कम् अच् परं समाश्रित्य सः यण् विधिः भवति इति शंका उदेति. अनिश्चये निश्चयजननं प्रकारान्तरेण सनिन्द उपालम्भ. अत्र अनिश्चयांशः निन्दा, निश्चयांशः उपालम्भः. अत्र इको जणचि इति सूत्रे अचि इति सप्तमी निर्देश रूपं लिंगं दृष्ट्वा तस्मिन्निति परिभाषा प्रवर्तते. प्रवृत्त्या च अच् उपश्लिष्टस्य इकः स्थाने जण स्यात् इति अर्थे अतिप्रसक्तं वारयति. अतः यण् विधौ यः नियमः आसीत् सः अनया परिभाषया निरस्य नियमत्वं सम्पादयति. एवञ्च ईकार रूपेण अच् उपश्लिष्टस्य उपास्य घटकस्य उकारस्य प्राप्तं यणादेशं वारयति.
शू घटकस्य उकारस्य इकः धी घटकस्य ईकार उपसृष्टस्य च जनादेशं निवारयति। अस्य सूत्रस्य कः अर्थः? अस्मिन् विषये चर्चा उपस्थाप्यते। इदं परिभाषा सूत्रम्। अत्र सूत्रे चत्वारि पदानि सन्ति। तस्मिन् इति सप्तम्यन्तं पदम्, इति अव्ययपदम्, निर्दिष्टे इति सप्तम्यन्तं पदम्, पूर्वस्य इति षष्ट्यन्तं पदम्। तस्मिन् इत्यत्र अधिकरणे सप्तमी, यस्य च भावेन भावलक्षणम् इति सति सप्तमी न भवति। अधिकरणे सप्तमी भवति कारक विभक्ति, सति सप्तमी भवति उपपद विभक्ति। उपपद विभक्तेः कारक विभक्तिः बलीयसी इति अनया परिभाषया सप्तम्याः बलवत्वात् अत्र अधिकरणे सप्तमी। अत्रार्थे संहितायाम् इति सूत्रस्थं भाष्यमपि प्रमाणम्। अधिकरणं नाम त्रिप्रकारम्। आधारः त्रिविधः। व्यापकम् अधिकरणम्, औपश्लेषिकम् अधिकरणम्, वैषयिकम् अधिकरणम्। शब्दस्य च शब्देन कः अन्यः अभिसंबन्धः भवितुम् अर्हति? अन्यत् अत उपश्लेषात्। इको जणच् अचि उपश्लिष्टस्य इति। यथा कटे सेते तत्रापि औपश्लेषिकम् अधिकरणं भवति। निर्दिष्टे इत्यत्र निःशब्दः नैरन्तर्यपरः अर्थात् व्यवधानभावस्य प्रतिपादकः अयं निर्दिष्ट शब्दः। दिस् धातोः अर्थः भवति उच्चारणक्रिया। अक्त प्रत्ययस्य अर्थः कर्म। एवं च सप्तम्यन्त बुद्धि अव्यवहिते उच्चारिते यत् कार्यं तत्पूर्वस्य बोध्यम् इति अर्थः। नेक्स्ट, तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रे इति शब्दः वर्तते। इति शब्दस्य कः अर्थः? किं प्रयोजनम् इति जिज्ञासायाम् उच्यते। घटः इत्यत्र घटपदात् घटशब्द प्रकारक घटादि अर्थ विशेष्यको उपस्थितिः भवति लोके। अर्थात् शब्दः विशेषणम् अर्थस्तु विशेष्यः। शास्त्रे तु घटाद्यर्थ प्रकारक शब्द विशेष्यक उपस्थितिः जायते। अर्थात् अर्थः विशेषणम् शब्दस्तु विशेष्यः। अतएव अग्नेर्ढक् इत्यादौ अग्न्यर्थवाचक अग्निशब्दात् ढक् प्रत्ययः इति अर्थो लभ्यते। इति शब्द समव्यवहारे तु लोके अर्थ प्रकारिका शास्त्रे शब्द प्रकारिका उपस्थितिः जायते। अतः तस्मिन् इति सूत्रे इति शब्द समव्यवहारात् अर्थस्य प्राधान्यं गृहीतं न तु शब्दस्य। तस्मिन् इति पदस्य कः अर्थः? तस्मिन् इति सप्तम्यन्तं पदं वर्तते। इति प्रथमान्तम् अव्ययपदं भवति। तत्र इति शब्द संयोगेन तस्मिन् इत्यस्य कीदृशः अर्थः समागच्छति इति प्रश्नः आगच्छति। तस्मिन् इत्यत्र तत्शब्दस्य स्वतन्त्रस्य सर्वनाम्नः निर्देशः स्यात्। स्वतन्त्रः शब्दः बुद्धिस्थम् अर्थं परामृशति।
अत्र सप्तम्यन्तं बुद्धिस्ततया तदुपलक्षितं सप्तम्यन्तं पदम अर्थः। एवं च इति शब्द समविव्याहारात् सप्तम्यन्त रूपार्थकस्य सप्तम्यन्त पद बुद्ध्यार्थकत्वं संपन्नम्। एतत्तु इति शब्दस्य कार्यं भवति। स्वतन्त्रस्य सर्वनामत्वस्वीकारे हेतुद्वयं नागेशेन प्रदत्तं तयथा व्याख्यानात् बहुलक्ष्य संस्कारानुरोधात् इति। व्याख्यानात् इत्यस्य अयम् आशयः यत् तस्मिन् इत्यस्य शब्दस्वरूपकत्वस्वीकारे तस्मिन् अणिच जुष्माकस्माकौ इति एकस्मिन् एव सूत्रे तस्मिन् इति परिभाषायाः उपस्थितिः स्यात्। यतो हि एकमेव सूत्रं वर्तते यत्र सूत्रे तस्मिन् इति पदम् अस्ति। सम्पूर्णायाम् अष्टाध्याय्यां न किमपि सूत्रम् अस्ति एतत् तस्मिन् अणिच इति सूत्रं विहाय यत्र तस्मिन् पदं वर्तते। अतएव एकस्मिन् एव सूत्रे अर्थात तस्मिन् अणिच जुष्माकस्माकौ इति सूत्रे एव तस्मिन्निति परिभाषा प्रवर्तते। एवं च अस्याः परिभाषायाः अन्यत् किमपि प्रवृत्तिस्थलं प्रयोजनं वा नास्ति। महाभाष्यकारेण उक्तं नैकं प्रयोजनं योगारम्भं प्रयोजयति इति। अर्थात एकस्य प्रयोजनस्य कृते एकं परिभाषासूत्रं न करणीयम्। लाघवात् तस्मिन् अणिच युष्माकस्माकौ इति सूत्रे एव तस्मिन् निर्दिष्ट पूर्वयोः इति अंशस्य सन्निवेशः करणीयः। अर्थात तस्मिन् निर्दिष्ट पूर्वयोः युष्माक अस्माकम् अणिच इति एकमेव सूत्रं करणीयं स्यात्। तदर्थं तस्मिन् अणिच जुष्माकस्माकौ तस्मिन्निति निर्दिष्ट पूर्वस्य इति सूत्रद्वयं न करणीयम्। यतो हि लघु शरीरे सूत्रे कर्तव्ये पृथक् सूत्रं पाणिनिना कृतम्। अतः सूत्रारंभ रूप व्याख्यानात् ज्ञायते यत्र तस्मिन्निति सप्तम्यन्त बोधकत्वं पदं वर्तते न तु स्वरूपपरम्। व्याख्यानात् अनुमीयते प्रतीयते ज्ञायते च तस्मिन्निति सप्तम्यन्तबोधकत्वम्। अत्र स्वरूपग्रहणं नैव भवति। बहुषु सप्तम्यन्तपदघटितसूत्रेषु तस्मिन्निति परिभाषायाः उपस्थितिः स्यात्। यथा इको यणति इत्यादौ। इको यणचि सूत्रे सप्तम्यन्तं पदम् अच्पदम् तस्मिन् अव्यवहिते उच्चारिते यत् यण् कार्यं तत्पूर्वस्य दध्यत्त इत्यत्र दधिघटक ईकारस्य जायते। दधि युक्त अत्र इति स्थिते इको यणचि इति सूत्रेण दधि घटकस्य ईकारस्य यकारादेशः जायते। यदि एतादृश अर्थः स्वीक्रियेत तर्हि तत्पदोत्तरं
सप्तमी विभक्ति ही न उचिता। पद साधुत्वार्थम प्राथम्यात् सुविभक्ते ही प्रयोगः समीचीनः स्यात् इति शंका उदेति। वस्तुतः सप्तम्यन्तानामेव पाणिनि बुद्धिस्तत्वम् इत्यत्र तात्पर्यग्राहकत्वेन अनुवादिका यम सप्तमी। सप्तम्यन्तम् एव पाणिनि बुद्धि विषयत्वं नान्यस्य इति बोधनाय सप्तमी विहिता इति नागेशः प्रतिपादयति। यत्र सप्तम्यर्थबोधः तत्रैव तस्मिन्निति परिभाषायाः उपस्थितिः इति बोधनाय एतादृशः प्रयासः कृतः। तत्र तस्मिन्निति अनुकरणम् अथवा नानुकरणम् इत्यस्मिन् विषये चर्चा क्रियते। अत्र सूत्रे तस्मिन्निति न अनुपूर्वीपरम् अर्थात स्वरूपपरकं नास्ति। अत्र तत्शब्दस्य न अनुकरणम्, अनुकरणं प्रायेण इति पद प्रयोग अपेक्षणेन परतंत्रं भवति। अतः अत्र सूत्रे अनुकरणं नैव विवक्षितम्। अनुकरणे तु महत् अनिष्टं प्रसज्येत। अनुकरणे तस्मिन् इति अनुपूर्वीरूपस्य तस्मिन् अनीच युष्माकस्माकौ इत्यादौ एव श्रवणं भवति। अतः अत्रैव सूत्रे तस्मिन्निति परिभाषायाः प्रवृत्तिः स्यात्, न तु अन्यत्र इको यणचि इत्यादौ तादृश अनुपूर्वीरूपस्य श्रवणाभावात् यं परिभाषा न प्रवर्तते। एवंच यौष्माकिनः अस्मभ्यं देहि इत्यत्र खञ् प्रत्ययस्य अस्मत् शब्दस्य अस्माक् आदेशस्य निवृत्तिरेव परिभाषा उपस्थितेः फलमस्ति। एतद् विहाय न किमपि फलं दृश्यते। अतः अनुकरणं न युक्तं न समीचीनम् इति नागेशस्य अभिप्रायः। तस्मिन् इति पदेन साकं निर्दिष्टे इति पदस्य कथम अन्वयः भवति इत्यस्मिन् विषये चर्चा उपस्थाप्यते। निर्दिष्टे इति सप्तम्यन्तं पदं तस्मिन् इति सप्तम्यन्तं पदं विशेष्य विशेषणयोः समानवचनकत्वे एव सामानाधिकरण्येन अन्वयः इति नियमो अस्ति। सप्तम्यन्त निर्दिष्टे इत्यनेन साकं सप्तम्यन्त तस्मिन् इत्यस्य समानाधिकरण्येन अभेदान्वयः स्यात्। एवंच निर्दिष्टे इति विशेषणैव अत्रापि विशेष्ये अधिकरणत्वबोधार्थं तस्मिन् इत्यत्र सप्तमी आवश्यकी। अन्यथा भिन्न विभक्तिकत्वात् समानाधिकरण्येन अन्वयः न स्यात्। निर्दिष्टे इति यत् पदम् अस्ति तत्तु सप्तम्यन्तं पदम्। अत्र कः सप्तम्यर्थः इति जिज्ञासायाम् उच्यते। अत्र उपश्लिष्टपदम् अध्याह्रियते। उपश्लेषः संबंधरूपः। उप नाम समीपे, श्लेषः नाम संबंधः, अर्थात समीपवृत्तित्वं भवति उपश्लेष शब्दस्यार्थः
एवं च निर्दिष्ट इत्यत्र औपश्लेषिकाधिकरणे सप्तमी विहिता। यथा कटे सेते इत्यत्र यादृशी अधिकरणे सप्तमी तथा निर्दिष्टे इत्यत्रापि तादृशी सप्तमी। यस्य च भावेन भावलक्षणमिति सूत्रेण विहिता सति सप्तमी। निर्दिष्टे इत्यत्र सति सप्तमी न स्वीकरणीया यतोहि उपपद विभक्तेः कारक विभक्ति बलीयसी इति परिभाषया सत्सप्तम्याः दुर्बलत्वात् तत्र च दीयते इति सूत्रे कयटेनापि एतदेव प्रतिपादितम्। अत्र कयटः वदति मासे गते इति प्रतीकम् आदाय मासे दीयते अत्र नैव अधिकरण सप्तमी। किं तर्हि यस्य च भावेन इति तत्र भवः इत्यत्र तु अधिकरण सप्तमी आश्रिता उपपद विभक्तेः इति न्यायात्। स्नुक्रमोः इति सूत्रेपि तस्मिन्निति परिभाषायां सत्यां सत्सप्तमी आश्रयणम् अयुक्तम् इति कयटः प्रतिपादयति। उपश्लेषः समीपवृत्तित्वं समीपवृत्तित्वं च वर्णयोः बौद्धम् इति वक्तव्यम्। बौद्धार्थः वैयाकरणैः अङ्गीकृतः। यतोहि एकबुद्धिविषयतया एव सामीप्यं पौर्वापर्यं च वक्तुं शक्यते इति नागेशेन समाहितम्। यद्यपि लोके भिन्न भिन्न कालोद्भवानामपि पौर्वापर्यं स्वीक्रियते। यथा लक्ष्मणात् पूर्वः रामः इति प्रयोगः दृश्यते। अत्र प्रयोगे भिन्न भिन्न कालोद्भवानां पौर्वापर्यम् अवलोक्यते। तथापि शास्त्रे एतादृश प्रयोगः अनभ्युगमः इति अस्माभिः उच्यते, न अभ्युपगम्यते। तस्मिन्निति निर्दिष्टे परिभाषायाः किं लिंगम् इति विचारे लिंगवती परिभाषा इति उच्यते। अतः तस्मिन्निति परिभाषायाः किं लिंगम् इति जिज्ञासायां सप्तम्यन्तपदस्य अर्थः लिंगम् इति नागेशेन प्रोक्तम्। अर्थात् सप्तम्यन्तपदस्य अर्थोपस्थितिः अस्याः परिभाषायाः लिंगम्। अत्र औपश्लेषिक सप्तमी स्वीकृता। अतः औपश्लेषिकाधिकरणबोधक सप्तम्यन्तपदबुद्ध्यार्थे तस्मिन्निति परिभाषायाः लिंगम्। यत्र औपश्लेषिक अधिकरणार्थक सप्तम्यन्तं पदं तत्र यं परिभाषा उपतिष्ठते तत्र निर्दिष्टे इति पूर्वस्य इति पदद्वयम् उपतिष्ठते। किम् अपेक्षया पूर्वस्य इति आकांक्ष्य सप्तम्यन्त पदार्थ अपेक्षया इति ज्ञातव्यम्। अत्र उपश्लेषः यथा पूर्वस्य भवति तथैव परस्यापि भवति। एवं च यथा अव्यवहितस्य भवति तथैव व्यवहितस्यापि भवति। अतः यं परिभाषा पूर्वस्य एव
अव्यवहितस्य एव इति नियमयति। अतः नियमार्थम इदं सूत्रम। तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रम नियमार्थम पाणिनिना प्रणीतम इति निष्कर्षः भवति। एवं च नियमद्वयं क्रियते, पूर्वस्य एव इति अव्यवहितस्य एव इति। अव्यवहितस्य एव पूर्वस्य इति अनयोः कथम अन्वयः भवति इति प्रश्नः आगच्छति। अत्र विचारे अव्यवहितस्य एव पूर्वस्य एव इति अनयोः एकवाक्यतया अन्वयो न भवति। क्वचित् उभयस्य उपस्थितिः भवति, क्वचित् एकस्य एव उपस्थितिः भवति। अतः नियमद्वयं पृथक् रूपेण उपादानं कृतं नागेशेन। न सर्वत्र अव्यवहितस्य एव पूर्वस्य एव इति अनयोः उपस्थितिः भवति। तत्र यस्य पक्षस्य आवश्यकता अस्ति तस्यैव उपस्थितिः पृथक् पृथक् रूपेण नियमद्वयम् उपस्थीयते। शतसप्तम्याम् अस्याः परिभाषायाः प्रवृत्तिः न भवति। केवलम् औपश्लेषिक अधिकरणे एव यं परिभाषा प्रवर्तते। यतो हि लक्ष्यानुरोधात् क्वचित् सतिसप्तमी आश्रीयते। यत्र सतिसप्तमी तत्र तस्मिन्निति परिभाषा न प्रवर्तते। यथा कारक प्रकरणे एकं सूत्रमस्ति कर्तृकर्मणोः कृति। अत्र सूत्रे कृति इति सप्तम्यन्तं पदं श्रूयते। कृत् शब्दस्य सप्तमी विभक्तौ एकवचने कृति इति रूपं भवति। परन्तु अत्र या सप्तमी सा तु सति सप्तमी स्वीक्रियते। अत्र अधिकरणे सप्तमी न भवति। अतएव कर्तृकर्मणोः कृति इति सूत्रस्य अर्थः भवति कृति सति प्रत्यासत्या तत् प्रकृत्यर्थ कर्तृकर्मणोः षष्ठी। अतः अत्र तस्मिन्निति परिभाषायाः प्रवृत्तिः न भवति। यदि तस्मिन्निति परिभाषायाः प्रवृत्तिः स्यात् तर्हि कृत् अव्यवहित पूर्वयोः एव कर्तृकर्मणोः षष्ठी स्यात्। एतादृशः अर्थः अस्माकं न इष्टः। यदि एवं भूतः अर्थः अस्माभिः परिकल्प्यते तर्हि कृतिः कृष्णस्य इत्यत्र षष्ठी न स्यात्। सिद्धान्तकौमुद्यां कर्तरि षष्ठी इत्यस्य उदाहरणं कृष्णस्य कृतिः इति प्रदत्तम्। कृतिः कृष्णस्य इति उदाहरणम्। अत्र कृदन्तं पदम् अस्ति कृतिः। कृधातोः भावे अर्थे स्त्रियाङ्किन् इति सूत्रेण तिन् प्रत्ययः भवति। अतएव कृतिः इति कृदन्तं पदम्। कृदन्त पदात् परस्य कर्तृवाचकं पदम् अस्ति कृष्णः। अतएव
कृष्णस्य षष्ठी प्राप्नोति, किंतु अधिकरण सप्तमी स्वीकारे अत्र कृदन्तात् परस्य कर्तुः कृष्णस्य षष्ठी विभक्ति न प्राप्नुयात्, यतोहि तत्र अव्यवहितस्य पूर्वस्य इति अर्थे कर्तृवाचकं कृष्ण पदम नास्ति। तथा च जगतः कृष्णः कर्ता इति वाक्ये व्यवहिते जगत रूपे कर्मणि षष्ठी न भवेत्। तत्र कर्तृकर्मणः कृति इति सूत्रे कर्मणः उदाहरणं लिखितेन प्रदत्तं जगतः कर्ता कृष्णः। यदि जगतः कृष्णः कर्ता इति लिख्यते तर्हि अत्र वाक्ये कर्मवाचकं पदं भवति जगत्, एवं च कृदन्त पदम् अस्ति कर्ता। क्रुधातोः तृच् प्रत्यये कर्ता इति पदं निष्पन्नम्, एवं च एतत् कृदन्त पदं भवति। किन्तु तत्र कर्मवाचक पदं भवति जगत्, एवं च कृदन्त पदं भवति कर्ता। अनयोः मध्ये व्यवधानात् षष्ठी न प्राप्नोति। स्नाल्लोपः इति सूत्रे भाष्येपि सत्सप्तम्यां तस्मिन्नीति परिभाषा नोपतिष्ठते इति नागेशेन उक्तम। नेक्स्ट, तस्मिन्नीति परिभाषायाः कानि अप्रवृत्तिस्थलानि सन्ति एतद् विषये चर्चा उपस्थाप्यते। यत्र सप्तम्यर्थस्य बोधः तत्रैव एषा परिभाषा उपतिष्ठते। अतएव नेट वशीकृति तस्मात् नुडचि डस्सी धुट् इत्यादौ सप्तमी विभक्तेः उच्चारणेपि तस्मिन्निति परिभाषा न प्रवर्तते। नेट वशीकृति इत्यत्र सप्तम्यन्तं पदम् अस्ति कृति। तस्मात् नुडचि इति सूत्रे अचि इति सप्तम्यन्तं पदम् अस्ति। डस्सी धूट् इति सूत्रे सी इति सप्तम्यन्तं पदम् अस्ति। किन्तु अत्र तस्मिन्निति परिभाषा न प्रवर्तते। यदि तस्मिन्निति परिभाषा प्रवर्तेत तर्हि अनिष्ट प्रयोगः उत्पद्यते। यथा न अश्वः अनश्वः, अत्र तत्पुरुषे समासे नय तत्पुरुषे समासे नुडागमः भवति। तर्हि अनया परिभाषया कुत्र नुडागमः इति प्रश्ने अव्यवहितस्य पूर्वस्य इति अर्थः आगच्छति। एतत्तु न सम्भवति। येषु षष्ट्यर्थे सप्तमी विभक्तेः प्रयोगः कृतः, अर्थात् डस्सी धुट् इति सूत्रे सी इति सप्तम्यन्तं पदं, किन्तु षष्ट्यर्थे सप्तम्यन्तं विहितं। डात् परस्य सस्य धुट् इति अर्थः, सस्य इति अर्थे सी इति प्रयोगः कृतः। अतः अत्र सप्तम्याः षष्ट्यर्थात् सप्तम्यर्थस्य बाधाभावात् यं परिभाषा न प्रवर्तते। निर्दिष्ट पदे दिस् धातुः वर्तते। दिस् धातुः अर्थ भवति उच्चारण क्रिया।
अतः सप्तम्यंत पद उच्चारणेन विधीयमानं कार्यम् इत्यर्थ स्वीकारात् यत्र सप्तम्यंत पदार्थः शब्द भिन्नः तत्र अस्याः तस्मिन् नीति परिभाषायाः उपस्थितिः न भवति। शब्द भिन्नस्य अर्थस्य उच्चारणं न संभवति। अतएव जनपदे लुप् इत्यादौ तस्मिन्निति परिभाषा न प्रवर्तते। जनपदे इत्युक्ते देशरूपः अर्थः न उच्चारितः असंभवात्। एवं च शब्दस्य निरन्तरः अर्थात् अव्यवहितः अर्थः नास्ति। जनपदे इत्यत्र सप्तम्यर्थः न शब्दः अपितु देशः। तस्य उच्चारणं न संभवति। उच्चारणकर्मता शब्दे वर्तते न तु अर्थे। अतएव जनपदे लुप् इति सूत्रे यद्यपि जनपदे इति सप्तम्यन्तं पदं वर्तते तथापि तस्मिन्निति परिभाषा तत्र न प्रवर्तते। तत्र औपश्लेषिकाधिकरणे यं परिभाषा प्रवर्तते। उपश्लेषस्य कः कालः इति जिज्ञासा उदेति। अतएव उपश्लेषस्य कालनिरूपणं करणीयम्। एकवर्णस्य उच्चारण अनन्तरम् अपरवर्णस्य उच्चारणे अर्धमात्राकाल व्यवधानं स्वाभाविकं भवति। अतः अधिककाल व्यवधानेन वर्णस्य उच्चारणे उपश्लेषः नास्ति। उच्यते तर्हि सूत्रे निर्दिष्टग्रहणं विफलम् संहिताधिकारश्च व्यर्थः। एतत्तु संहितायां सूत्रे भाष्ये निर्दिष्टम्। यदि द्वयोः वर्णयोः उच्चारणसमये अर्धमात्राकालव्यवधानं स्वाभाविकं भवति तर्हि अधिककालव्यवधानेन यदि उपश्लेषः एव नास्ति तर्हि तस्मिन्नीति निर्दिष्टे पूर्वस्य इति सूत्रे निर्दिष्टग्रहणं किमर्थं? संहिताधिकारः पाणिनिना किमर्थः कृतः? एतादृशः प्रश्नः संहितायाम् इति सूत्रे भाष्ये पतञ्जलिना उपस्थापितः। पदानाम् अर्धमात्रा अधिककाल व्यवधानेन उच्चारणं भवति अवग्रह। एतादृशम् उच्चारणं केवलं वैदिकानां पदपाठे दृश्यते। यदि संहिताधिकारस्थसूत्रेण विहितं कार्यम् अवग्रहे न प्रवर्तते तद अभिन्न शास्त्रेण विहितस्य कार्यस्य प्रवृत्तिः इति व्यवस्था प्रत्याख्यानपक्षे कथं संभवति इति शंका उदेति। अवग्रहे अपि अग्नाविष्णु इत्यत्र आनङ्रूते द्वन्द्वे इति सूत्रेण आनङ्गादेशः इष्यते। परन्तु अधिककालव्यवाये उपश्लेषः न संभवति। अतः
अवग्रहे उत्तरपदस्य परस्य अभावेन आनंगादेशो न प्राप्नोति इति जिज्ञासा उदेति। अस्याः जिज्ञासायाः वारणाय नागेशः समाधत्ते यत् अवग्रहे एव वा अवग्रहे च संप्रदाय एव शरणम्, अर्थात आनंगादि विषये आनंगादेश अनंतरम एव अवग्रह स्वीकर्तव्यः, ततः पूर्वम अवग्रह न स्वीकरणीयः। अन्यत्र तु देशरूपात् कार्यात् पूर्वम अवग्रह। अकृत व्यूहाः पाणिनीयाः इति एका परिभाषा वर्तते। तन्निमित्तं विनाश उन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति पाणिनीयाः इति परिभाषायाः अर्थः नागेशेन भट्टोजीदीक्षितेन प्रतिपादितः। कयटेनापि इयं परिभाषा स्वीकृता, किन्तु परिभाषायाः अर्थः भिन्नतया प्रतिपादितः। निमित्तस्य विनाशे नैमित्तिकस्यापि विनाशः इति अर्थः तेन प्रदर्शितः। अनया परिभाषया उपश्लेषस्य विनाश संभावनायां पूर्वम् आनंग न स्यात् इति शंका जागर्ति। वस्तुतः दीक्षितस्य मते अकृत व्यूहा परिभाषा अनित्या भवति। यत्र इष्ट सिद्धि भवति तत्रैव अकृत व्यूहा परिभाषा प्रवर्तेत। यत्र इष्ट सिद्धि न भवति तत्र परिभाषायाः अनित्यत्वं प्रदर्श्य परिभाषायाः प्रवृत्तिः न भवति। नागेशमते तु अकृत व्यूहा परिभाषा नास्ति एव। यं परिभाषा नागेशेन परिभाषेन्दुशेखरे प्रत्याख्याता। एवं च भाष्ये अपि यं परिभाषा नोपलभ्यते। भाष्ये अनुक्तत्वात् यं परिभाषा नास्ति इति नागेशस्य अभिप्रायः, अतः लक्ष्ये न कश्चन दोषः। पदकारे हि सूत्रानुकरणं कर्तव्यं, किन्तु सूत्रेण पदकाराणाम् अनुसरणं न भवति इति भाष्यवचनेन शास्त्रसंकेतस्य संहितादेः तदनुसारी सूत्रान्तरकरणं न भवति इति प्रतीयते। अधिककालव्यवधाने अपि संहिताधिकारात् बहिर्भूतानां सूत्राणां प्रवृत्तिः इति ज्ञापनाय संहिताधिकारः उपयुज्यते इति मतमपि न समीचीनम्। यतोहि भाष्ये संहिताधिकारः प्रत्याख्यातः। परिभाषायाः अंशत्रयं वर्तते। तस्मिन्निति परिभाषायाः अंशत्रयं भवति। पूर्वत्वम्, अव्यवहितत्वं, षष्ट्यंशश्च। यत्र यावानंशः सिद्धः तत्र तम् अंशं परित्यज्य अंशान्तरम् उपस्थापयति यं परिभाषा। सीतुक् इति सूत्रे तस्मिन्निति परिभाषायाः अंशत्रयस्य उपस्थितिः जायते। नस्य पदान्तस्य से परे तुक् वा स्यात् इति सूत्रार्थः। अत्र
सन शंभु इत्यत्र से परे तुकागमे प्राप्ते कुत्र कस्य च सह आगमः स्यात् इति जिज्ञासायां तस्मिन्नीति परिभाषया पूर्वत्वम् अव्यवहितत्वं षष्ट्यंशश्च इति अंशत्रयम् उपस्थाप्य सकारस्य अव्यवहित पूर्वस्य नकारस्य तुकागमो भवति इति निर्णयो जायते। इको जणचि इत्यत्र तस्मिन्नीति परिभाषया अंशद्वयं समुपस्थाप्यते। अत्र इकः इति षष्ट्यन्तस्य निर्देशात् षष्ट्यंशं विहाय यं परिभाषा अंशद्वयम् उपस्थापयति। प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्य सुपः इति सूत्रे केवलम् एकः अंशः उपतिष्ठते, स भवति अव्यवहितत्वांशः। अत्र अव्यवहितत्वांशमात्रस्य उपस्थितिः भवति। अत्र सूत्रे उच्चारितेन पूर्वशब्देन पूर्वत्वं निर्दिष्टम्, अतः इत्यनेन षष्ट्यंशः सिद्धः। अतएव अंशद्वयं नोपतिष्ठते, एकः अंशः एव उपतिष्ठते। पूर्वस्य इत्यत्र षष्ठी विभक्ति। अत्र कः षष्ट्यर्थः इति विचारः उपस्थाप्यते। तस्मिन्नीति परिभाषा उपस्थितायाः षष्ट्याः स्थानि निरूपित संबंध मात्रार्थबोधकत्वं नास्ति, किंतु विधेयान्वयी संबंध मात्रम् इष्टानुरोधेन संबंध विशेषः निर्णीयते। आगम विधौ अपि यं परिभाषा उपतिष्ठते। आनेमुक् इत्यादौ आगम विधौ आगमस्य पूर्व संबंधित निर्णयाय तस्मिन्नीति परिभाषायाः उपस्थितिः भवति। अतएव पूर्वस्य इत्यत्र न स्थानषष्ठी, तत्र स्थान निरूपित संबंधस्य अन्वयो न संभवति। अतएव अवयव अवयविभाव संबंधः परिकल्पितः। तत्र पूर्व संबंधित्व निर्णयस्य इष्टत्वादेव पूर्वस्य इत्यत्र न स्थानषष्ठी इति सिद्धान्तः। संबंध विशेष आकांक्षायाः उत्थापनं न संभवति, यतोहि अस्याः परिभाषायाः प्रवृत्तेः विधिसूत्रे एव तदर्थस्य निर्णयो जायते। गुणानां परार्थत्वात् असंबन्धः समत्वात् इति न्यायेनापि षष्ठी स्थाने योगा इत्यस्याः तस्मिन् सूत्रघटके पूर्वस्य इति स्थले परिभाषात्वेन द्वयोः परार्थत्वात् परस्परम् अन्वयः न संभवति। तस्मिन्नीति सूत्रस्य परिभाषात्व व्यवहारः इति विषये चर्चा क्रियते। तस्मिन्नीति सूत्रे परिभाषात्व व्यवहारः कथं भवति इति शंका याति। इको जणचि इत्यादौ अस्याः परिभाषायाः उपस्थित्या पदैकवाक्यतया लक्ष्य संस्कार वाक्यार्थबोधः जायते। अतः व्यवहिते पूर्वस्मिन् परस्मिन् च यण् प्राप्तेः अभावेन अनियम प्रसंगोपि नास्ति। वस्तुतः अस्मिन् शास्त्रे नियमपदेन परिसंख्यायाः व्यवहारो भवति। अत्र नियमपदम् अर्थसिद्ध नियमपरम् सूत्राभाव संभावनायां यत् प्राप्तं तस्य निवारकत्वेन
नियमत्वं विधिः अत्यन्तम् अप्राप्तौ नियमः पाक्षिके सति तत्र चान्यत्र च प्राप्तौ परिसंख्येति गीयते। इत्थं पाक्षिके प्राप्ते नियमो भवति। नियमे विधिवाक्येन प्राप्तः अर्थः पक्षे प्राप्तः पक्षे च प्राप्तः परिसंख्यायां तु सदा विधिवाक्य विहितः अर्थः प्राप्तः। परिभाषायाः अभावे व्यवहिते अव्यवहिते पूर्वस्मिन् परस्मिन् सति विधिसूत्रं प्रवर्तेत। विधिसूत्रस्य व्यवहिते कृते अपि अव्यवहिते प्राप्तिः अस्त्येव। अतः सदा प्राप्तत्वेन अयं परिसंख्या विधि एवं च व्यवहितादौ विधिसूत्रस्य प्रवृत्तिः परिसंख्यया वार्यते। इत्थं सूत्रस्य अर्थविचारः अस्माभिः कृतः। अस्य सूत्रस्य निष्कर्षः एवं भवति तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषासूत्रम् तस्मिन् इत्यत्र अधिकरणे सप्तमी न तु सत्सप्तमी। निर्दिष्ट इत्यत्र निःशब्दः नैरन्तर्यपरः दिस् धातोः अर्थः उच्चारणक्रिया अक्तप्रत्ययस्य अर्थो भवति कर्म। निर्दिष्ट इत्यत्रापि अधिकरणे सप्तमी। तस्मिन् इति सूत्रे इति शब्द समविव्याहारात् अर्थस्य प्राधान्यं गृहीतं न तु शब्दस्य। तस्मिन् इत्यत्र तत्शब्दस्य स्वतन्त्रस्य निर्देशः स्यात्। स्वतन्त्रः शब्दः बुद्धिस्थम् अर्थं परामृशति। अत्र तस्मिन् इति पदं सप्तम्यर्थबोधकं। यत्र सप्तम्यर्थबोधः तत्रैव तस्मिन् इति परिभाषा उपतिष्ठते। तस्मिन् इति न आनुपूर्विपरकम् अर्थात् स्वरूपपरकम्। निर्दिष्ट इति पदेन साकं तस्मिन् इति पदस्य समानाधिकरण्येन अभेदान्वयः स्यात्। सप्तम्यन्त पदस्य अर्थो लिंगम् अस्याः परिभाषायाः। यत्र औपश्लेषिकार्थक सप्तम्यन्तं पदं तत्रैव इयं परिभाषा उपतिष्ठते। सत्सप्तम्यां इयं परिभाषा न प्रवर्तते। अतः कर्तृकर्मणः कृति इत्यत्र अस्याः परिभाषायाः प्रवृत्तिः। यत्र षष्ट्यर्थे सप्तम्याः प्रयोगः तत्रापि इयं परिभाषा न प्रवर्तते यथा नेट् बसीकृति इत्यादौ। यत्र सप्तम्यन्त पदार्थः शब्दभिन्नः तत्र एषा परिभाषा नोपतिष्ठते यथा जनपदे लुप् इत्यादौ। पदानाम् अर्धमात्रा अधिककाल व्यवधानेन उच्चारणम् अवग्रह। अग्नाविष्णु इत्यत्र आनङ्गदेशानन्तरम् एव अवग्रह भवति। नागे समते अकृतविभा परिभाषा नास्ति। दिखतमते तु यं परिभाषा अनित्या। पूर्वत्वम् अव्यवहितत्वं षष्ट्यंशश्च इति अंशत्रयम् अस्याः परिभाषायाः वर्तते। पूर्वस्य इत्यत्र न स्थानषष्ठी। आगमविषयेपि तस्मिन्निति परिभाषा प्रवर्तते। तत्र व्याख्यानं सम्पन्नम्।